पाण्डुच्छायोपवनवृतयः केतकैः सूचिभिन्नैः नीडारम्भैर्गृहबलिभुजामाकुलग्रामचैत्याः पय्यासन्ने परिणतफलश्यामजम्बूवनान्ताः सम्पत्स्यन्ते कतिपयदिनस्थायि हंसाः दशार्णाः पाण्डुच्छायोपवनवृतयः केतकैः सूचिभिन्नैः नीडारम्भैः गृहबलिभुजाम् आकुलग्रामचैत्याः त्वयि आसन्ने परिणतफलश्यामजम्बूवनान्ताः पच्यन्ते कतिपयदिनस्थायि हंसाः दशार्णाः सम्पत्स्यन्ते इति क्रियापदम् के सम्पत्स्यन्ते दशार्णाः सम्पत्स्यन्ते यतः पूर्वश्लोके किञ्चित् विलम्बः सञ्जायते मेघस्य गमने तत्र यक्षः प्रार्थयते किञ्चित् आसु गच्छ तम् अग्रे कार्यमस्ति इति कृत्वा अग्रे किम् आयाति इति वदति दशार्णाः नाम जनपदाः कान्स्टिट्युएन्सी यथा अत्र सौत् मेड्रास् कान्स्टिट्युएन्सी नार्त् मेड्रास् कान्स्टिट्युएन्सी वेस्टर्न् कान्स्टिट्युएन्सी इत्यस्ति किल कान्स्टिट्युएन्सी जनपदानां सङ्गोष्ठी यथा सौत् मेड्रास् कान्स्टिट्युएन्सी इति मैलापुर अडयार् गिण्डि एतत् सर्वं तत्र आगच्छति किल तादृशं जनपदाः कतिपय जनपदाः सन्ति दशार्णाः अग्रे गत्वा दशार्णाः सम्पत्स्यन्ते दशार्णाः कीदृशाः इति तत्र कतिपय विशेषणानि दत्तानि अत्र विशेषणानि पाण्डुच्छायोपवनवृतयः केतकैः सूचिभिन्नैः पाण्डुच्छायोपवनवृतयः दशार्णाः सम्पत्स्यन्ते गृहबलिभुजां नीडारम्भैः आकुलग्रामचैत्याः दशार्णाः सम्पत्स्यन्ते परिणतफलश्यामजम्बूवनान्ताः दशार्णाः सम्पत्स्यन्ते कतिपयस्थायि हंसाः दशार्णाः सम्पत्स्यन्ते त्वयि आसन्ने एतत् सर्वं कथं भवति त्वयि आसन्ने त्वयि समीपे प्राप्ते त्वयि आगते इत्यर्थः त्वयि आसन्ने वर्षाकाले सम्प्राप्ते वसन्तकाले सम्प्राप्ते इति श्लोकः अस्ति किल काकः काको पिकः पिकः इति पाण्डुच्छायोपवनवृतयः कैतकैः सूचिभिन्नैः कैतकमुकुलानि सन्ति कैतकपुष्पमुकुलानाम् अग्रे सूच्याकृति अग्रभागः सूचिवत् अग्रभागः पुष्पाणां कैतकपुष्पाणां सूचिवत् अग्रभागः तत्र किञ्चित् विकसनं भवति तेषां पुष्पाणां विकासः भवति सूचिभिन्नानि भवन्ति सूचिभिन्नैः केतकैः त्वयि आसन्ने सूचिभिन्नैः केतकैः पुष्पित अर्धपुष्पित कैतकपुष्पैः दशार्णानाम् उपवनेषु कैतकपुष्पाणि इदानीम् अर्ध विकसितानि सन्ति तेन किं भवति तेन पाण्डुच्छाया श्वेतकान्तिः भवति श्वेतकान्तिमूर्छित उपवनानि तानि कैतकवृक्षकैरेव कण्टकवृक्षकैरेव वृतयः भवन्ति हेड्ज् प्लांट भवति वृतिः नाम हेड्ज् प्लांट वृतिः नाम काम्पौण्ड् इत्यपि अर्थः काम्पौण्ड् आवरणं वृतिः शालः प्रकारः इति उपवनवृतयः कैतकैः सूचिभिन्नैः पाण्डुच्छायोपवनवृतयः येषु ते दशार्णाः यत्र दशार्ण जनपदेषु उपवनवृतयः सन्ति ते पाण्डुच्छाया मूर्छिताः भवन्ति सूचिभिन्नैः कैतकैः पाण्डुच्छाया मूर्छित नाम संपूर्ण इति पूरित इति अर्थः सूचिभिन्नैः कैतकैः पाण्डुच्छायोपवनवृतयः दशार्णाः पुनः वर्षारम्भे एव जलपातभयात् पक्षिणः किं कुर्वन्ति नीडानिर्माणं कर्तुम् आरभन्ते नीडारम्भैः अत्र गृहबलिभुजां गृहबलिभुक् काकः गृहबलिभुजः काकाः काकपक्षिणः गृहबलिभुजां काकपक्षिणां काकानाम् इत्यर्थः गृहबलिं गृहे दत्तबलिं भुञ्जते इति गृहबलिभुक् भुजः
तेषां गृहबलिभुजाम् इत्यर्थः। गृहबलिभुजां नीडारम्भैः, नीडं नाम कुडु, नीडारम्भैः गृहबलिभुजां नीडारम्भैः आकुलाः ग्रामचैत्याः, आकुलाः व्याप्ताः इत्यर्थः। आकुलाः व्याप्ताः ग्रामचैत्याः, ग्रामचैत्याः नाम ग्रामं मार्गवृक्षाः इत्यर्थः। मार्गवृक्षाः नीडैः व्याप्ताः, आकुलग्रामचैत्याः। चैत्यः नाम बुद्धविहारः अपि, ग्रामेषु विद्यमान बुद्धविहारेष्वपि गृहबलिभुजः नीडानिर्माणं कुर्वन्ति इति कृत्वा अर्थद्वयमस्ति अत्र ध्वन्यते। गृहबलिभुजां नीडारम्भैः आकुलग्रामचैत्याः दशार्णाः परिणतफलश्याम जम्बूवनान्ताः। वर्षाकालारम्भे एव जम्बूवृक्षाः सन्ति किल, तेषां फलानि परिपक्वानि भवन्ति। यदा परिपक्वानि भवन्ति श्यामवर्ण शोभया ते शोभन्ते इति परिणत परिपक्व इत्यर्थः। पूर्णतया पक्व फलैः श्यामभूतानि जम्बूवनानि, अन्तः नाम शोभा। परिणत फलश्याम जम्बूवनान्ताः, जम्बूवनैः शोभिताः। परिणत पक्व फलश्याम जम्बूवनान्ताः दशार्णाः सम्पत्स्यन्ते त्वय्यासन्ने नाम आरम्भे, वर्षाकालारम्भे, त्वयि आसन्ने वर्षाकालारम्भे स्थायी हंसाः स्थितः हंसपक्षिणः अपि दशार्णजनपदेषु तिष्ठन्ति। कतिचन दिनानामेव तत्र तिष्ठन्ति हंसाः। किमित्युक्ते वर्षारम्भे मेघं दृष्ट्वा मानसगमनं कुर्वन्ति, मानसगमने शवः भवन्ति हंसाः इति कृत्वा कानिचन दिनानि तत्र तिष्ठन्ति। जनपदेषु, दशार्णजनपदेषु कतिपयदिनानि, कानिचन दिनानि एव स्थायी तिष्ठन्ति हंसाः। तिष्ठतः हंसान् त्वं पश्यसि सम्पत्स्यन्ते ते विहंगाः, हंसाः विहंगाः सम्पत्स्यन्ते। दशार्णाः यत्र कतिपयदिनस्थायी हंसाः येषु ते दशार्णाः सम्पत्स्यन्ते। दशार्णाः येषु कतिपयदिनस्थायी हंसाः भवन्ति तादृशदशार्णाः सम्पत्स्यन्ते। परिणतफलश्याम जम्बूवनान्ताः येषु तादृशदशार्णाः सम्पत्स्यन्ते। गृहबलिभुजां नीडारम्भैः आकुलग्रामचैत्याः येषु ते दशार्णाः सम्पत्स्यन्ते। त्वया सूचिभिन्नैः कैतकैः पाण्डुच्छायोपवनवृतयः येषु तादृशदशार्णजनपदाः त्वया सम्पत्स्यन्ते इत्यर्थः। हे मेघ, त्वय्यासन्ने सन्निकृष्टे सति दशार्णाः नाम जनपदाः सूचिभिन्नैः, सूचिषु मुकुलाग्रेषु भिन्नैः विकसितैः। केतकी मुकुलाग्रेषु सूचि स्यात् इति शब्दान्वये केतकैः, केतकीकुसुमैः पाण्डुच्छाया हरितवर्णाः उपवनानां वृतयः कण्टकशाखावरणाः येषु ते तथोक्ताः। प्राकारो वर्णः सारः प्राचीरं प्रान्ततो वृत्तिः इत्यमरः। तथा गृहबलिभुजां काकादिग्रामपक्षिणां नीडारम्भैः कुलाय निर्माणैः। कुलायं नाम नीडं, कुलायो नीडमस्त्रियाम्, अस्त्रियां नाम द्वैलिङ्गम् इत्यमरः। चित्यायाः इमानि चैत्यानि रथ्यावृक्षाः मार्गवृक्षाः, रथ्यावृक्षाः मार्गवृक्षाः। चैत्यम् आयतने बुद्धवन्द्ये च उद्देशपादपे। चैत्यं नाम आयतने, आयतनं नाम गृहमित्यर्थः। बुद्धवन्द्ये, बुद्धवन्द्ये आयतने बुद्धविहारः इत्यर्थः। च उद्देशपादपे,
उद्देशपादपे नाम मार्गे विद्यमान पादपः नाम वृक्षः मार्गे विद्यमान वृक्षः मार्गवृक्षः इत्यपि अस्ति इति विश्वः आकुलाः संकीर्णानि ग्रामेषु चैत्यानि येषु ते प्रसक्ताः तथा परिणतैः पक्वैः फलैः श्यामानि यानि बिम्बुवनानि तैः अन्ताः रम्याः मृतौ अवसिते रम्ये समाप्तौ अन्त इष्यते इति शब्दार्णवे अन्त शब्दस्य अर्थः मृतौ अन्तः मृतः इत्यस्ति अवसितः अवसमाप्तः इत्यस्ति समाप्तौ रम्ये रम्याः शोभनाः इत्यर्थः तथा कतिपयेषु एव दिनेषु कानिचन दिनेषु स्थायिनः हंसाः येषु ते भक्ताः एवं विधाः सम्पत्स्यन्ते भविष्यन्ति कोटा युवति स्तोक कतिपय इत्यादिना कतिपय शब्दस्य उत्तरपदत्वेपि न तच्छब्दस्य उत्तरत्वम् अस्त्यस्य शास्त्रस्य प्रायिकत्वात् यत्र तत्र इति तच्छब्दस्य उत्तरत्वं नास्ति इति अर्थः प्रायिकत्वात् पाण्डुच्छायोपवनवृतयः केतकैः सूचिभिन्नैर्नीडारम्भैर्गृहबलिपूजामासुवग्रामचैत्याः वय्यासन्ने परिणतवलस्यापजम्बूवनान्तात् सम्पत्स्यन्ते कतिपयदिनस्थायि हंसादशार्णाः